भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते
दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा।
भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते
दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा।
भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते
दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा।
भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते
दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा।
भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते
दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा।
भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते
दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा।
भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते
दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा। भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रः दुरादेव पलायन्ते दत्तात्रयं नमामि तं। मुञ्च मुञ्च हुं फट् स्वाहा।